Namaste, dear friends and readers. Wish you all a very happy Ramanavami. On this auspicious day, we will chant the 108 names of Rama. Om Atha Shri Ramashtotra Shatanama Stotram Shri Ramo Ramabhadrascha Ramachandrascha Shashvataha राजीवलोचन श्रीमान राजेंद्रो रघुपुंगवः जानकी वल्लभो जयित्रो जितामित्रो जनार्दनः विश्वामित्रः प्रियोदान्तः शरणत्राणतत्परः वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसल्येयः करध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरकोदण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवाधिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः आदिपुरुषः परमपुरुषो महापुरुष एव च पुण्योदयो दयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवाराशिः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासात् धनुर्धरः सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परञ्ज्योतिः परं धामः पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः। श्रीरामाष्टोत्तरशतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतां भक्तिपूर्वकं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः. The Palashruti says, whoever recites this 108 names of Rama 3 times a day during the Sandhya Kala, the conjunction periods, with devotion, they are liberated from the sorrow of worldliness, bhavatapa nivarakam, and they attain wealth, sampatkaram. Thank you for listening.